रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। अस्मद्गुरुभ्यो नमः, सर्वेभ्यो नमः। प्रथमतः संस्कृत भारती तः आयोज्यमाने अस्मिन् कार्यक्रमे भगवतः रामभद्रस्य गुणान् श्रावयितुम् अवकाशं प्रदत्तवद्भ्यः जयपुरप्रान्त्यस्य अधिकारिवर्येभ्यः सर्वेभ्यः धन्यवादान् व्याहृत्य अद्यतनं विषयं प्रारभे। येन क्रमेण भगवता वाल्मीकिना गुणाः पृष्टाः तेनैव क्रमेण वयम् अनुभवन्तः स्मः। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः। भगवतः सत्यवाक्यत्वम् इदानीम् अस्माभिः अनुभवनीयम्। भगवतः गुणाः यथा प्रकाशिताः सन्ति श्रीरामायणे वयम् अनुभविष्यामः इति कथनमात्रेणैव आनन्दः जायते। सर्वत्र सत्यवाक्यत्वं महीयते। सर्वेष्वपि तत्तत् पात्रेषु हरिश्चन्द्रे, युधिष्ठिरे, इतरेष्वपि महापुरुषेषु सत्यनिष्ठत्वं, सत्यसन्धत्वम् इतरान् सर्वानपि गुणान् अतिशय्य प्रकाशते। यतः सत्यस्य अन्यादृशो महिमा गीयते, सर्वेष्वपि शास्त्रेषु अनुभूयते च। स्वयं भगवान् सत्यं परं धीमहि इति स्तूयते। सत्यस्य सत्यम् इति भगवान् स्तूयते। सत्यमेव सत्यं तावत् भगवत्स्वरूपम् इति मन्यते सर्वैः अस्माभिः। सत्यसन्धत्वं, सत्यनिष्ठत्वम् इदानीं भगवतः वक्तव्यम्। तस्य प्रभावः अन्यादृशः भवति इति इदानीं वक्तव्यम्। भगवतः सत्यसन्धत्वरूपगुणः वर्तते इति कथ्य चेत् अद्य इदं भुक्तवान्, लड्डुकं भुक्तवान्, रोटिकां भुक्तवान् इति यथावस्थित घटनाकथनेन भगवतः सत्यसन्धत्वसाधने कोऽपि गुणः न स्यात्। यथा अस्माभिरपि तादृशं सत्यं कदाचित् विस्मृत्य उच्यते। प्रायः झूठ ही खाना, झूठ च बेना इत्युक्तरीत्या अस्माकं जीवनं। तथापि कदाचित् भगवत्कृपया अस्माकमपि मुखात् वक्त्रात् सत्यवचनानि निस्सरन्त्येव। तादृशानि सत्यवचनानि आदाय अत्र भगवद्गुणानुभवः न क्रियते। भगवतः सत्यसन्धत्वगुणानुभवे अस्माभिः इदानीं द्वेधा अनुभवक्रमः स्वीक्रियते। एकः क्रमः सत्यसन्धत्वस्य प्रभावः कीदृशः इति। सत्यम् इत्यत्र सर्वसम्मतं भगवतः सत्यवाक्त्वं स्वीकृत्य भगवतः सत्यवचस्त्वस्य कीदृशः प्रभावः, कीदृशो महिमा भगवता वाल्मीकिना प्रदर्शितः इति एकः क्रमः। अनुभवस्य अन्यः क्रमस्तावत् भगवती असत्यसन्धत्वाशङ्का क्रियते, ततः परं तस्य समाधानं क्रियते। ततः पूर्वं सत्यम् इति किम् इति प्रायः लोके पृच्छ्यते चेत् किं वदन्ति? वस्तु यथा वर्तते तथा तत् ज्ञात्वा, यथा ज्ञातं तथा तस्य वचनम्, इदं सत्यवचनम् इति लोके उच्यते। वस्तुनः यथा स्वरूपं, वस्तुनः ज्ञानं, यथा ज्ञातं वचनम्, इदं सत्यं भवति इति प्रायः सर्वैः उच्यते। यदि कश्चित् शुक्तिकां रजतं ज्ञात्वा तद् रजतम् इति वदति चेत् सः सत्यं वदति इति प्रायः लोके नोच्यते। परन्तु अस्माभिः सत्यस्य परिभाषणं तादृशं न क्रियते। यथा ज्ञातं
तथा वचनं तदेव सत्यवचनम् इति वक्तुं शक्यते। वस्तुनः स्वरूपं यादृशं वर्तते तत् यथा तथं विज्ञाय यथा ज्ञातं तथा वचनम् इति कथनस्य आवश्यकता नास्ति। यतः भगवान् कदाचित् आत्मानं स्वभक्तानां परतन्त्रं प्रख्यापयति। स्वयं भगवान् सर्वेश्वरः अहं भक्तपराधीनः अस्वतन्त्र इव द्विज इति दुर्वाससम्प्रति भगवतः उक्तिः इयम्। अम्बरीषोपाख्याने अहं भक्तपराधीनः इति आत्मानं कथयति, अस्वतन्त्रः इव इति आत्मानं ख्यापयति भगवान्। सर्वस्वतन्त्रस्य भगवतः निरङ्कुशैश्वर्यस्य भगवतः अन्यपराधीनत्वं व्याहतं न सम्भवति। परन्तु भगवान् कथयति भगवतः स्वरूपं किम्? भगवतः स्वरूपं स्वातन्त्र्यं भगवतः स्वरूपे वर्तते, परन्तु भगवान् आत्मानं परतन्त्रं ख्यापयति। यदि वयं ब्रूमः यथावस्थितं वस्तु विज्ञाय, भगवान् यथावस्थितं स्वस्वरूपं सर्वस्वतन्त्रस्वरूपं न जानाति वा? आत्मानं परन्तु भक्तपराधीनं ख्यापयति। अत्र एवं विशकलनीयं, भगवतः दृष्ट्या यद्यपि भगवान् सर्वस्वतन्त्रः, स्वतन्त्रोऽपि भगवान् आत्मानं भक्तपराधीनं मन्यते। आत्मनः मान्यतानुसारेण भगवान् आत्मानं पराधीनं कथयति। अतः यदि एवम् उच्यते, सत्यस्य परिभाषा एवं क्रियते, वस्तु यथा वर्तते तथा ज्ञातव्यं, तस्य तथैव स्वरूपं वक्तव्यम् इति उच्यते चेत् भगवान् असत्यं भाषते इति भवेत्। तर्हि अतः अस्माभिः किं कथनीयं? यथा येन यद् ज्ञातं तत् तथैव उच्यते चेत् तत् सत्यम् इति स्वीकर्तव्यं। भगवान् आत्मानं भक्तस्य पराधीनं मन्यते, अतः आत्मानं भक्तपराधीनं कथयति। अतः भगवद्वचनं सत्यं, यथा ज्ञातं तथा वदति। तर्हि अत्र पुनः शङ्का भवति, तर्हि भगवान् आत्मनः स्वरूपं सम्यक् न जानाति वा इति। तथा नास्ति, भगवान् आत्मनः स्वरूपं जानाति एव, परन्तु सर्वस्वतन्त्रः भगवान् आत्मानं भक्तजनस्य परतन्त्रमपि कर्तुं शक्नोति। यथेच्छम् आत्मानं भगवतः अहं पराधीनः भक्तस्य अहं पराधीनः अस्मि इति मन्तुं भगवान् शक्नोति। अतः यथा मननं भगवतः भाषणम् अस्ति। अतः भगवान् अहं भक्तपराधीनः इति वाक्ये असत्यं न भाषते। यथा मतं तथैव वदति। यथा कामलदोषपीडितः रोगी वैद्योपकण्ठं वैद्यनिकटं गत्वा यदि कथयेत् अहं पाण्डुरमपि शङ्खम् इदानीं पीतम् उपलभे इति, तर्हि वैद्यः अयम् असत्यं वदति इति न चिन्तयति, अयं सत्यमेव वदति इति चिन्तयति सः। यद्यपि शङ्खः यथा वर्तते तथा इदानीम् अयं न जानाति रोगी, पाण्डुरमपि शङ्खं पीतं जानाति अयं रोगी, तथापि सः वैद्यः तस्य वचनं सत्यं मत्वा उपचारेण संयोजयति। अतः वस्तु यथा वर्तते तथा विज्ञाय वक्तव्यमिति नास्ति, यथा ज्ञातं तथा उच्यते चेदेव तत् सत्यवचनं भवति इति सत्यस्य एकः विषयः उक्तः। इदानीं भगवतः अनेकेषु नामसु सत्यः इति सत्यनामा इति भगवान् कीर्त्यते सर्वत्र। उपनिषत्सु वेदेषु प्रायः सत्यशब्देन साक्षात् ब्रह्म भगवान् उच्यते एव। श्रीमद्भागवते इदानीमेव उक्तं सत्यं परं धीमहि इति प्रारम्भे एव सत्यशब्देनैव भगवान् स्तूयते, भगवान् ध्यायते।
गर्भस्तुतौ अपि सत्यस्य सत्यं ऋतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः इति भगवतः सत्यात्मकत्वमेव देवताभिः भृशं स्तुतं। तस्य सत्यस्वरूपस्य भगवतः सत्यवाक्त्वे तत्र किं वैलक्षण्यं वर्तते, तत्र किम् आश्चर्यावहं वर्तते इति अस्माभिः शङ्कितुं शक्येत। परन्तु भगवत्सम्बन्धात् सत्यवाक्त्वमपि सत्यवचनत्वमपि परमरुचिकरं रसकरं भवति। इदानीं श्रीरामावतारप्रसङ्गः, अतः गुणकथा मन्दाकिनी प्रवहति। अतः तदनुरोधेन भगवतः रामभद्रस्यैव चरितम् आलम्ब्य भगवतः सत्यसन्धत्वम् अनुभूयते अस्माभिः। श्रीरामायणे कश्चित् प्रसङ्गः वर्तते। भगवतः सत्यसन्धत्वस्य प्रभावख्यापनपरः। अस्माभिः लोके दृश्यते कश्चित् योगेन अतिमानुषाणि कार्याणि आचरति योगबलेन, कश्चित् तपोबलेन लोकान् तेषु लोकेषु सञ्चरति, काचित् पातिव्रत्यबलेन सूर्यगतिमपि स्तम्भितवती, काचित् स्वपातिव्रत्यबलेन तिस्रोऽपि मूर्तिः ब्रह्म विष्णु रुद्रात्मिकाः स्व अपत्यानि आकलितवती। एवं तत् धर्मबलात् तत् धर्मनिष्ठाबलात् अतिमानुषं सामर्थ्यं प्राप्य तस्य धर्मस्य प्रभावं ख्यापितवन्तः महापुरुषाः अनेके। तथैव सत्यस्यापि प्रभावं बहुधा महात्मभिः प्रभावः ख्यापितः वर्तते। युधिष्ठिरस्य इदानीं कीर्तिः सत्यसन्धत्वेनैव, हरिश्चन्द्रस्य कीर्तिः सत्यसन्धत्वेनैव। सत्यस्यैव महिमा एतावत्पर्यन्तं तयोः कीर्तिः वर्तते। रामभद्रने यत् सत्यसन्धत्वं तस्य प्रभावः कीदृशः इति अस्माभिः वर्ण्यते। इदानीं तपोबलस्य कः प्रभावः? तपोबलस्य प्रभावः विश्वामित्रः महर्षिः मानुषं त्रिशङ्कुं सशरीरं देवलोकं प्रेषयामास। तदर्थम् अभिनवानेव लोकान् ससर्ज इति अस्माभिः पुराणेषु श्रूयते, पठ्यते। तपोबलेन नूतनाः एव लोकाः स्रष्टुं शक्यन्ते इति। तपोबलेन अन्यः अपि कश्चित् स्वयं तु गन्तुं शक्यते एव, अपरोऽपि कश्चित् तत्तल्लोकेषु प्रेषयितुं शक्यते तपोबलमहिम्ना इत्यपि पुराणेषु दृष्टम्। इदानीं सत्यसन्धत्वबलेन भगवता किं कृतम् इति इदानीं द्रष्टव्यं। ततः पूर्वम् अस्यैव उपोद्घातरूपेण एकां कथां श्रावयामि। श्रीरङ्गे वैष्णवाचार्याणां राजधानीभूते क्षेत्रे कलिवैरिदासनामा महान् कश्चित् आचार्यः विरेजे। तत्रैव अपरे आचार्याः आसन्, मध्यवीतिभट्टारकाचार्याः। ते आचार्याः कलिवैरिदास आचार्याणां गोष्ठ्यां न आगच्छन्ति। तत्र कारणं किमपि भवेत्। पण्डितानां स्वभावः बोद्धारो मत्सरग्रस्ताः इति शास्त्रेषु कीर्तितप्रकारेण येन केनचित् कारणेन ते तावत् भट्टाः कलिवैरिदास आचार्याणां गोष्ठ्याम् अन्वयं न लभन्ते, न गच्छन्ति। अहं पण्डितः इति तेषां वर्तते एव ज्ञानं। वस्तुतः ते पण्डिताः एव। ते
राजसभायामपि पण्डिताः आसन्। एकदा राजसभां प्रति गतवन्तः। तत्र रामायणस्य चर्चा समजनि राज्ञा पृष्टम्, अयि भट्टमहोदयाः आचार्याः, भगवता रामचन्द्रेण मानवमर्यादाम् अनुल्लङ्घ्य एव सर्वाः अपि लीलाः आचरिताः इति श्रूयते, इदं सत्यं वा इति। तैः आचार्यैः उक्तं सत्यं, स्वयं भगवानेव अन्ते कथयति आत्मानं मानुषं मन्ये इति। रामायणे प्रारम्भे एव भगवान् वाल्मीकिः भगवतः हार्दं विज्ञाय पृच्छति, ऊन्वस्मिन् साम्प्रतं लोके गुणवान् कस्य वीर्यवान् इति गुणवन्तं पृच्छति। भगवान् नारदश्च तैर्युक्तः श्रूयतां नरः इति प्रारभते। अतः आरम्भे तत्र उभयोः अपि ऋषिवर्ययोः वाक्येन स्वयं भगवतश्च वाक्येन भगवता मानवमर्यादा अनुल्लङ्घिता इति विज्ञायते। अस्तु, राज्ञा ओम् इत्युक्तं। तर्हि अत्र इयम् आशङ्का, भगवता जटायुषे मोक्षः कथं प्रदत्तः इति। यदि मानवमर्यादा अनुल्लङ्घिता तर्हि भगवता जटायुषे मोक्षः कथं प्रदत्तः? यतः मोक्षप्रदत्वं भगवतः एव असाधारणो धर्मः। केनापि मनुष्येण जीवेन मोक्षः प्रदातुं न शक्यते। इमाम् आशङ्कां श्रुत्वा तेषाम् उत्तरस्फूर्तिः न जाता। ते तत्रैव राजभवने कञ्चित् अपरं साधुं अभिगम्य तं पृष्टवन्तः। भवान् तावत् कलिवैरिदास आचार्यस्य गोष्ठ्यां गच्छति, तत्र कलिवैरिदासमहोदयस्य प्रवचनानि शृणोति। कदाचित् तेषां प्रवचनेषु इयम् आशङ्का, अस्याः आशङ्कायाः समाधानं च आगतं वा? आशङ्का इयं वर्तते, मानवमर्यादाम् अविलङ्घ्य लीलाः कृतवता भगवता रामेण जटायुषे मोक्षः कथं प्रादायी इति आशङ्का। अस्याः आशङ्कायाः विषये कापि चर्चा, अस्याः आशङ्कायाः समाधानं वा कलिवैरिदासगुरूणां गोष्ठ्यां सञ्जातं वा इति भट्टमहोदयैः पृष्टम्। सः साधुः वैष्णवः सत्वरम् उदतरत्, आमाम् एतादृशी शङ्का जाता, उत्तरं च तैः दत्तम् इति। किम् उत्तरं? तत्र उत्तरं वर्तते, भगवतः रामचन्द्रस्य वैभव प्रख्यापनावसरे महाराजो दशरथः कैकेयीं प्रति इदं वदति, रामस्तावत् राज्यं नाकाङ्क्षति त्वत्तः मत्तः वा। सः स्वयमेव सर्वान् जेतुं समर्थः, सर्वम् अर्जितुं समर्थः। तस्य सामर्थ्यं त्वं न जानासि कैकेयी। तस्य सामर्थ्यं कीदृशं? सः दीनान् दरिद्रान् जेतुं समर्थः। कथं? दानेन। दानरूपो यो गुणः, तेन दानरूपेण गुणेन सः सर्वानपि दीनान् जयति, सर्वानपि दरिद्रान् दुःखिनः जयति। ये धनदरिद्राः तेभ्यः धनदानेन, ये विद्यादरिद्राः तेषां कृते विद्यार्थम् अनुग्रहदानेन, तत्र तत्र भिन्नभिन्नप्रकारकं दानं भगवता क्रियते। दीनान् दानेन राघवः जयति, शत्रून् अपि जयति, सर्वान् शत्रून् जयति। कथं? धनुषा युधि शात्रवान्, शात्रवान् शत्रून् धनुषा, एकेन धनुषा। तत्र धनुषि बाणसन्धानस्य आवश्यकता अपि नास्ति। धनुविस्फारघोषेणैव, धनुर्ज्याविस्फारघोषेणैव शत्रवः पलायन्ते। धनुषैव सर्वानपि शत्रून् सः जेतुं समर्थः। गुरून्, एतावत् गुरवः सन्ति, विद्यया अधिकाः, ज्ञानेन अधिकाः, निरपेक्षाः, विरक्ताः, तानपि अयं जयति। कथं जयति? गुरून् शुश्रूषया धीरः, गुरून् शुश्रूषया जयति। गुरवः अपि अस्य वशीभवन्ति।
अस्य श्लोकस्य मकुटभूतं पादं वदामि इदानीं। प्रथमं पादम् अस्य श्लोकस्य पदं वदामि। सत्येन लोकान् जयति दीनान् दानेन राघवः गुरून् शुश्रूषया धीरः धनुषा युधिशात्रवान् इति श्लोकः। कलिवैरिदासगुरुभिः अयं श्लोकः उदाहृतः। अत्र महाराजः दशरथः अथवा महाराजस्य दशरथस्य मुखात् भगवान् वाल्मीकिः किं प्रतिपादयति? सत्येन लोकान् जयति इति। भगवतः सत्यसन्धत्वस्य अयं प्रभावः, सत्यनिष्ठत्वस्य अयं प्रभावः यत् सः सर्वानपि लोकान् जयति। सर्वेपि लोकाः अस्य वशीभवन्ति। यथा भगवान् विश्वामित्रः तपोबलेन लोकान् जितवान्, स्वेच्छानुसारेण त्रिशङ्कुं देवलोकपर्यन्तं देवलोकसीमापर्यन्तं प्रेषितवान्। तादृक् तपोबलं भगवतो विश्वामित्रस्य अस्य रामभद्रस्य सत्यबलं तादृक् वर्तते। सत्यसन्धत्वबलेनैव अयं सर्वानपि लोकान् जितवान् इति तैः कलिवैरिदासगुरुभिः समाधानं दत्तम् इति उक्तं तैः। तच्छ्रवणानन्तरम् इदमेव उत्तरं भट्टमहोदयैः राज्ञः समीपे उक्तं। राज्ञा यत् सत्कृतं यत् प्रदत्तं दक्षिणारूपेण तत्सर्वम् आनीय कलिवैरिदासगुरूणां चरणारविन्दयोः समर्प्य तैः क्षमायाचना कृता इति सा कथा अन्या। अत्र किम् अस्माभिः द्रष्टव्यं? सत्यसन्धत्वस्य प्रभावः कीदृशः इति। एतादृशः प्रभावः कुत्रापि न दृष्टः। भगवता इदानीं किं सिद्धमिदं? भगवता जटायुषे मोक्षदानं यत्कृतं ईश्वरेण सता मोक्षप्रदानं कृतम् इति न। ईश्वरः सन् भगवान् मोक्षं प्रददौ जटायुषे इति न। तर्हि किं? मनुष्यः स्वसत्यसन्धत्वबलात् मोक्षस्य अनर्ह योनौ समुत्पन्नाय जटायुषे मोक्षं प्रददौ। सत्यस्य एतावान् महिमा वर्तते इति केनचित् नरेण सम्पूर्णेऽपि इतिहासे प्रदर्शितः चेत् अयं महिमा, सः नरः तैर्युक्तः श्रूयतां नरः अयं रामाख्यः नरः एव। एवं मानुषमर्यादाम् अनतिलङ्घ्य एव भगवता जटायुषे सत्यसन्धत्वमहिम्ना मोक्षः प्रदत्तः इति। अत्र च प्रमाणम् अयं श्लोकः सत्येन लोकान् जयति इति। वैकुण्ठलोकमारभ्य सर्वानपि लोकान् रामः सत्यसन्धत्वबलादेव जितवान्, न तु ईश्वरत्वबलात्। तत् स्वामी वर्तते, वैकुण्ठलोकस्य स्वामी वर्तते, सर्वेषां लोकानाम् अयं स्वामी वर्तते, सर्वब्रह्माण्डाधिनायकः वर्तते। अतः लोकं ददौ, वैकुण्ठलोकं जटायुषे ददौ इति न, किन्तु मानुषेण सता राघवेण सत्यसन्धत्वबलेनैव जटायुषे मोक्षः प्रदत्तः इति अस्माभिः वक्तव्यम् इति। एतावता भगवतः सत्यसन्धत्वस्य प्रभावः उक्तः। एतादृशं सत्यसन्धत्वं कुत्रापि नास्ति। अत्र बहुधा तुलना क्रियते महाराजे दशरथे भगवति रामे च सत्यसन्धत्वं कुत्र वर्तते इति। तत् इदानीं तुलना मास्तु। यतः महाराज दशरथापेक्षया श्रीरामभद्रे उत्कर्षकथने कदाचित् भगवतो मनसेपि रोचते वा न वा, अतः तत् तुलना मास्तु। इतरैः भक्तैः साकमपि भगवतः इदानीं तुलना मास्तु। परन्तु बहुधा यदि अस्माभिः तुलना क्रियते चेत् सत्यसन्धत्वस्य सर्वत्रापि सत्यसन्धत्वम् उपाधिग्रस्तं प्रतीयते। भगवतः सत्यसन्धत्वम् अस्माभिः परिशील्यते चेत्। अतः कुत्रापि सत्यनिष्ठायाम् एतादृशः प्रभावः नास्ति। सत्यनिष्ठया कदाचित् मनुष्यः सूर्यं स्तम्भयेत्, जलं वा स्तम्भयेत्। सत्यनिष्ठया जीवितम् अपि पुनः पुनरुज्जीवयेत्। परन्तु सत्यसन्धया एव, सत्यनिष्ठया एव कञ्चित् मोक्षं लम्भयति इति केनापि न कृतम् एतावता। एतावत् प्रकर्षः, सत्यनिष्ठायाः प्रकर्षः भगवति राघवे एव दृश्यते।
इति अयं सत्य भगवती विद्यमानस्य सत्यसन्धत्वस्य अनुभवे अयम् एकः प्रकारः। अतः यदा वयं ब्रूमः सत्यस्य श्रीमद्भागवते यदा देवताः भगवन्तं स्तुन्वन्ति सत्यस्य सत्यं ऋतसत्यनेत्रम् इति, तदानीम् उच्यते भगवतो रामभद्रस्य रामावतारे भगवतः सत्यसन्धाम् अनुसन्धायैव इदानीं देवाः भगवतः सत्यात्मकत्वं स्तुन्वन्ति इति। अस्तु, तदस्तु। इतः परं भगवती कदाचित् सत्यात् स्खलनमपि दृश्यते इति आशंका क्रियते। तस्य आशंकायाश्च समाधानं क्रियते। यदा महाराजः दशरथः वनगमनार्थं भगवन्तं प्रेरयति, तदानीं राज्यं वा वनवासो वा वनवासो महोदयः इति भगवतः रामभद्रस्य वचनम् अस्माभिः अवलोक्यते। महोदयः इदं तावत् कर्म, अयं तावत् कर्मविशेषः महोदयः भवति नाम कस्यापि जीवने यत्र सर्वोत्कर्षकारी समयः आगच्छति, येन कर्मणा सर्वोत्कर्षः लभ्यते सम्पूर्णे जीवने, तदानीमेव महोदयशब्दः उच्चार्यते। उदयास्तु अनेके भवन्त्येव जीवने, उदयाः अस्तमयाः भवन्त्येव, उच्छ्रायः निपतनं भवत्येव, परन्तु महोदयः कदा उच्यते? महोदयः जीवने एकवारं भवति। अयं मम जीवनस्य महोदयः इति। भगवता रामभद्रेण किमुच्यते? वनगमनवेलायां राज्यप्राप्तिः महोदयः कस्यापि कृते। भगवता किमुच्यते? राज्यं वा वनवासो महोदयः इति भगवतः वाक्यं। वनवासः मम कृते महोदयः वर्तते। एतादृश उत्कर्षः मया न लभ्यते अन्यथा जीवने। मम जीवने सर्वोत्कृष्टं कार्यं, सर्वोत्कृष्टं फलं वनवासः इति भगवतः वचनात् अस्माभिः विज्ञायते। इदानीं भगवता सत्यमुक्तम् इति अस्माभिः चिन्तनीयम्। अस्तु, अयमेव रामभद्रः जटायुषः मरणानन्तरं किं कथयति? राज्यभ्रंशः, अयं भगवतः श्लोकः, राज्यभ्रंशः वने वासः नष्टा सीता हतो द्विजः ईदृशीयं मम लक्ष्मीः निर्दहेदपि पावकम्। लक्ष्मण समीपं जटायुषः अन्तिमचर्मशरीरं स्वस्य जङ्घायां विद्यमानं पश्यन् भगवान् विलपति प्रलपति। भगवतः आक्रोशः, विलापः अन्यादृशः तत्र पाषाणहृदयस्यापि हृदयं कम्पेत, तथा भगवान् विलपति। तदा भगवतः इदं वाक्यं, राज्यभ्रंशः वने वासः नष्टा सीता हतो द्विजः मया कीदृक् दुःखम् अवाप्तं लक्ष्मण पश्य इति एकस्मिन्नेव श्वासे दुःखचतुष्टयं परिगणयति। ईदृशीयं मम अलक्ष्मीः, मम इदं यत् अलक्षणं कुलक्षणं मयि विद्यमान, मम यत् दुर्भाग्यवत्ता, मम या अलक्ष्मीः, सा अलक्ष्मीः पावकमपि निर्दहेत् मां कुतो न निर्दहति? पावकमपि भस्मिसात् कुर्यात् इयम् अलक्ष्मीः मां कुतो न करोति इति भगवान् आक्रोशति। तस्मिन् समये अलक्ष्मीकार्यत्वेन यानि दुःखानि जनितानि तानि दुःखानि गणयति। राज्यभ्रंशः वनेवासः नष्टा सीता हतो द्विजः इति। इदानीं चतुर्षु दुःखेषु एकस्मिन्नेव श्वासे गणितेषु भगवतः अन्तर्हृदये खेदः वर्तते इति अस्माभिः विज्ञायते अस्मात् श्लोकात्। इदानीम् अस्माभिः किं चिन्तनीयं? राज्यभ्रंशे भगवतः दुःखं नासीत् तदानीं। राज्यं वा वनवासो महोदयः इति भगवता उक्तं तदानीम्। इदानीं पुनः अयमेव रामः कथयति, राज्यभ्रंशः वनवासः महोदयः इति तत्र उक्तम्। इदानीं वनवासः अलक्ष्मीकार्यत्वेन दुःखत्वेन भगवान् निर्दिशति। राज्यभ्रंशः वनेवासः
सीता नष्टा सीता इदम् अङ्गीक्रियते, नष्टा सीता हतो द्विजः इदम् अङ्गीकृतं, परन्तु राज्यभ्रंशस्य वनवासस्य च अलक्ष्मीकार्यत्वं कथं, तस्य दुःखदायित्वं कथं, भगवतैव महोदयत्वम् उक्तम्। इदानीं भगवतः वचनयोः व्याहतिर्दृश्यते, अतः सत्यवाक्त्वं भगवतः कथं सिद्ध्येत् इति गम्भीरः अयं प्रश्नः। अस्माकम् आचार्याः सन्ति, तैः समाहितम्, अतः अस्माभिः लब्धम्, अन्यथा अस्मद्बुद्ध्या इदं समाधानं कदापि न सम्भवति। रसिकाग्रशेखराः ते रसिकाग्रगण्याः, तैरेव समाधातुं शक्यते एवम् अद्भुतं समाहितं तैः। इदानीं भगवतः हार्दं किम् इति अस्माभिः द्रष्टव्यम् इति तेषां समाधानं। पूर्वमेव उक्तं सत्यस्य परिभाषणवेलायां यथा मतं तथा वचनम् एव सत्यवचनं। यस्मिन् समये मया यथा मतं कामलरोगग्रस्तः शङ्खं पीतं कथयति चेत् तस्य तद्वचनं तदानीं सत्यं। कामलरोगा व्यपगमे अरोगस्य तस्य वचनं शङ्खः पाण्डुरः इति, तदानीम् अरोगस्य तस्य तदेव वचनं सत्यं। पूर्वं रोगग्रस्तवेलायाम् अनेन शङ्खस्य पीतत्वम् उक्तम्, इदानीम् अनेन शङ्खस्य श्वेतत्वम् उच्यते, अतः परस्परम् अस्य वचनयोः व्याहतिर्वर्तते इति कोऽपि सचेताः विवेकी पुरुषः न कथयति। यथा तदानीम् अनुभूतं तथा उक्तं, यथा इदानीम् अनुभूयते तथा अनेन उच्यते इति। अस्तु, तस्य तु भ्रमः अस्ति, रोगवशात् तस्य भ्रमः सञ्जातः, अपीतमपि शङ्खं पीतत्वेन अयम् अगृह्णात्, अतः शङ्खं पीतम् उक्तवान्। रोगग्रस्तवेलायां रामभद्रस्यापि भ्रमः जातः वा, वनवासो महोदयः इति कथनवेलायां भगवतः भ्रमः जातः वा, भ्रमो जातो वा, भगवतः प्रमा जाताः वा इति स्वयम् आकलयतु। अस्माभिः भगवतः हार्दमुच्यते इति आचार्याणां समाधानम् आचार्योक्तदिशा उच्यते, कलिवैरिदास आचार्योक्तदिशा उच्यते। इदानीं मया तावत् ये तावत् गुणानाम् अर्थाः कया रीत्या स्वयमेव न क्रियते। कलिवैरिदास आचार्य इदानीमेव ये आचार्याः कीर्तिताः, तैः आचार्यैः तत्र तत्र उक्तदृशा तैः रामायणव्याख्यानमिति पृथग्व्याख्यानं तु न कृतं, परन्तु तेषां प्रवचनेषु, तेषां लिखितप्रवचनेषु तत्र तत्र रामायणश्लोकान् उद्धृत्य ते व्याख्यान्ति। तेषां व्याख्यानेषु उपलभ्यमानाः अर्थाः उच्यन्ते। तैः कथं समाहितं? भगवान् वनवासः महोदयः इति कुतः कथयति इत्थं। भगवतः सर्वस्वं किं? भगवतः परो धर्मः कः? भगवतः किमर्थं भगवान् अवतारं करोति? भगवतः न्यायप्रदानार्थम् अवतारं करोति वा न? यदि न्यायः एव दातव्यः तर्हि वैकुण्ठे लोके विद्यमानः एव सर्वेभ्यः अपि न्यायं दातुं समर्थः। कर्मफलप्रदानाय अवतारं करोति वा, दुष्टनिग्रहाय अवतारं करोति वा, धर्मपरित्राणाय अवतारं करोति वा? स्वयं भगवानेव भगवद्गीतासु परित्राणाय साधूनां विनाशाय च दुष्कृताम् इति अवतारप्रयोजनानि उक्ता। स्वयमेव अयं कृष्णः किं कथयति? जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन इति अवतार रहस्यं यः विजानाति तस्य फलं मोक्षः इति सः स्वयमेव उक्तवान्। अतः केवलधर्मपरित्राणं वा साधुपरित्राणं दुष्टनिग्रहः एव भगवतः अवतारकारणम् इदमपि कारणं भगवद्वचनादेव, परन्तु इदमेव कारणम् इति वक्तुं न शक्यते। यतः स्वयं भगवान् कथयति जन्मकर्म च मे दिव्यम् इति। अत्र रसिकाः एवं वर्णयन्ति, जन्मकर्म च मे दिव्यं, ममापि दिव्यं, मम कृतेपि दिव्यं, मम जन्मकर्म रहस्यम् अहमपि न जानामि इत्यर्थः इति रसेन उच्यते, तदन्यत्। अतः भगवान् किमर्थम् अवतारं करोति? प्रथमतः भगवतः अवतारस्य मुख्यं प्रयोजनं वर्तते साधुजनरक्षा, साधुजनसङ्ग्रहणं। सर्वेषां कृते स्वरूपविज्ञानम् उत्पादनीयं। स्वस्वरूपं ब्रह्मस्वरूपं प्रकाशनीयं।
जनानां सर्वान् अपि स्वाङ्के निवेशनीयं, सर्वेपि आलिङ्गनीयाः इति भगवान् अवतरति। यदि भगवान् अयोध्यायां राजा एव अभविष्यत् तर्हि सः राजधर्मानुसारं दुष्टेभ्यः दण्डान्, शिष्टेभ्यश्च अनुग्रहान् अकरिष्यत्। परन्तु दुष्टनिग्रहः शिष्टानुग्रहश्च भगवता रामेण सतैव कर्तव्यम् इति नास्ति। भगवता सौशील्यरूपगुणः प्रकाशनीयः। सौशील्य, सौहार्द, मार्दव, आर्जव, औदार्यरूपाः अनेके ये गुणाः सन्ति, एते गुणाः प्रकाशनीयाः। एतेषां गुणानां प्रकाशः श्रीवैकुण्ठलोके कदापि न भवति। तत्र दयाख्यस्य गुणस्य प्रकाशः न भवति। कुतः? तत्र दयनीयः कश्चिन्नास्ति। तत्र सौशील्याख्यस्य गुणस्य प्रकाशः न भवति, यतः तत्र निकृष्टः कश्चिन्नास्ति। तत्र अनुग्रहस्य रूपस्यापि गुणस्य प्रकाशः न भवति, तद् अनुग्राह्योऽपि कश्चिन्नास्ति। परमं साम्यमुपैति दिव्यम् इति वेदोक्तरीत्या सर्वेपि भगवत्साम्यमापन्नाः। अतः सौहार्दाख्यस्य तत्र भगवतः अनेके गुणाः मुधाभावमापन्नाः वर्तन्ते परे लोके। अयोध्यायां भगवान् राजभावे स्थितः अपि एतान् गुणान् प्रकाशयितुं न प्रभवति। अतः सर्वेषाम् एतेषां गुणानां प्रकाशनेन अवतारकाले ये जनाः सन्ति तेषाम् आवर्जनम्, अवतारपश्चात् कालेपि ये भविष्यन्ति गुणप्रकाशनद्वारा, गुणानुसन्धानेन तेषामपि भगवति रामे आवर्जनं, मयि आवर्जनं सम्भवेत् इति धिया भगवान् अवतरति। अवतारप्रयोजनमेव, अवतारस्य उत्कर्षः तदैव सिद्ध्येत् यदा भगवान् वनं गच्छति। अतः तदानीं भगवता उक्तं वनवासो महोदयः इति। तदानीं तथा वचनं वक्तुः भगवतः इदं हार्दम्। इदानीं राज्यभ्रंशः, वनेवासः, नष्टा सीता हतोद्विजः इति कथनवेलायां भगवतः हृदयं किम्? इदानीं मया लोकः अनुग्राह्यः, सर्वत्र कृपापूरः, उद्वेलनीयः इति सङ्कल्पेव अहं वनमागतवान्। परन्तु इह आगत्य किं कृतं मया? यः पञ्चवटी प्रवेशसमये एव उक्तवान् अहं तव पितृतुल्यः अस्मि, अत्रैव निकटे एव आश्रमं कृत्वा अत्रैव राम पञ्चवट्यामेव वस, उभावपि भ्रातरौ यदि कदाचित् वनं गत्वा विचरथः तदानीं सीतायाः रक्षाभरः मयि वर्तते, अहं तां रक्षिष्यामि। अतः त्वं निस्त्रासः अत्रैव पञ्चवट्यां वासं कुरु इति यः भगवन्तं स्वागतम् इति स्वागतीकृत्य स्थानं दत्तवान्, तावतैव भगवती सञ्जाता कृतज्ञता। अहं किं कुर्याम् अस्य पक्षिणः कृते, किं दद्याम्? पितृतुल्यत्वम् आत्मनः प्रख्यापितवान्, मां वत्स इति उक्तवान्। मया कर्तव्यः यः सीतायाः रक्षाभारः, सः भारः स्वोपरि सः आरोपितवान्। अस्मै पक्षिणे किं दद्याम् इति व्याकुले भगवती सः पक्षी भगवत् प्रत्युपकारकरणात् पूर्वमेव जानक्याः देव्याः कृते स्वप्राणानपि त्यक्तवान्। तद्दृष्ट्वा भगवतः हृदयं सर्वथा विद्रुतं, विदारितम्। अपि ग्रावा रोदिति अपि दलति वज्रस्य हृदयम् इति कथनानुसारं भगवतः अपि हृदयं विदलितं। तदानीं भगवता उक्तं यस्मै प्रयोजनाय अहम् आगतः वनं प्रति तत्तु प्रयोजनं न सिद्धं, प्रत्युत विपरीतमेव सञ्जातं। ये गुणाः मया प्रकाशनीयाः आसन् ते गुणाः अपि विफलीभूताः। यत्र प्रकाशः करणीयः आसीत् तत्र प्रकाशः न प्राप्तः गुणेन। अतः मम राज्यभ्रंशः
व्यर्थः, वने वासः अपि दुःखकरः इति अनर्थकरः इति तदानीम् एतद् वचनं वचनं वक्तुः भगवतः अयमभिप्रायः इति समाहितं। यथा अस्माभिः उच्यते अहं ग्रामं गच्छामि, ग्रामे एवं करिष्यामि, ग्रामे तत् करिष्यामि इति ग्रामं प्रति गम्यते। ग्रामे गत्वा कश्चित् कोरोना काले तत्रैव अवरुध्यते चेत् अहं तत्र नगरे एव समीचीनः आसम्, अत्र आगत्य न तत्र गन्तुं शक्यते, न अत्र आगन्तुं शक्यते, इदानीं पीडितः अस्मि इति कथयति। पूर्वं ग्रामगमनं मम सौभाग्यम् इति चिन्तितवान्, उक्तवान्, तदानीं तस्य वचनं सत्यम्। इदानीं ग्रामगमनस्य यत् प्रयोजनं तत् न सिद्धम्, अतः ग्रामगमनं मम व्यर्थं, मम दुःखाय इति यद्वदति तदपि सत्यम्। अतः भगवतः वचने उभयत्र विरोधो नास्ति। प्रयोजन अलाभात् भगवता एवं वचनम् उच्यते इति अस्माकम् आचार्यैः अत्र निर्वाहः कृतः। तर्हि भगवतः अपि कर्मणः मोघत्वं सम्भवति वा? अमोघकर्मा खलु भगवान् इति अस्माभिः प्रश्नः पुनः कर्तुं शक्यते। भगवतः कदापि सत्यसङ्कल्पस्य, सत्यकामस्य, सत्यकर्मणः भगवतः कर्मणां मोघत्वं कदापि न सम्भवति। यदि भगवतः कर्म वनगमनरूपकर्म मोघः स्यात् तर्हि सत्यकर्मत्वं भगवति न स्यात्। सत्यकर्मत्वाभावे भगवति सत्यनिष्ठा अपि न स्यात् इति सिद्ध्यति। यतः सत्यस्य प्रतिष्ठा भगवती वर्तते, सत्यं भगवति प्रतिष्ठितं, यद् वदति भगवान् तदेव सत्यं भवति। अतः भगवतः इदानीं मोघकर्मत्वं नास्ति इति वक्तव्यं। तत् कथं वक्तव्यं? तत् भगवतः हृदयाभिप्रायेण राज्यभ्रंशे वनवासः इति श्लोकः भगवद् हृदयाभिप्रायेण एव वनवासो महोदयः इति वाक्यद्वयमपि निरूढं। भगवतः अमोघकर्मत्वं, भगवतः सत्यकर्मत्वं तु वास्तविकस्थितिम् आदाय वक्तव्यं भवति। जटायुषे भगवता मोक्षप्रदानमेव कृतम्, अतः वन आगमनस्य यत् प्रयोजनं, आगमनस्य प्रयोजनं किं? तत्तज्जीवानां स्वस्वरूपशिक्षणं। तत्स्वरूपशिक्षा जटायुषे भगवता करणीया इति नाभूत्। सः स्वयमेव मम जीवनं, मम प्राणाः, मम अयं देहः सर्वं श्रीरामार्पणमस्तु, श्रीसीतार्पणमस्तु इति सर्वं भगवदर्पणं कृतवान्। इदम् आत्मसमर्पणम् इति नवधा भक्तौ, तत्र नवसु भक्तिषु अन्तिमं पर्व आत्मनिवेदनम्, आत्मसमर्पणम् इति अन्तिमपर्वणि विद्यमानेन जटायुषा सा भक्तिः प्रख्यापिता। अतः तस्मै यद्देयं तद्भगवता दत्तमेव। अतः वने वासस्य, वन आगमनस्य यत् प्रयोजनं तत्प्रयोजनं न सिद्धम् इति न। तत्प्रयोजनं सिद्धमेव। जटायुषे मोक्षप्रदानं भगवता कृतमेव। जटायुषः अपि स्वरूपं पूर्वमेव भक्तेषु सर्वप्रथमं तत्र भगवतः सेवाकारिषु भक्तेषु वने प्रथमः जटायुः, अयमेव सेवां कृतवान्। अयं प्रथमः एव सेवाकारिषु भक्तिषु सेवकेषु प्रथमः जटायुः आत्मसमर्पणमेव कृतवान्, आत्मनिवेदनं कृतवान् भगवते इति तस्य स्वरूपमपि प्रकाशितं, स्वगुणः अपि प्रकाशितः, भक्तगुणः अपि प्रकाशितः भवति अस्मिन् सन्दर्भे इति कृत्वा भगवतः मोघकर्मत्वं न सम्भवति। इत्थं भगवतः सत्यकर्मत्वं, भगवतः सत्यसन्धत्वं, सत्यसन्धत्वबलात् भगवता मोक्षः प्रदत्तः जटायुषे इत्यपि उक्तं। सत्यसन्धत्वम् अनन्तरं भगवती व्याहतवचस्त्वं नास्ति इत्यपि निरूपितम्। अद्य एतावता विरन्तुमीहे। पुनः आगामिनि सप्ताहे यावत् शक्यं भगवतः गुणान् अनुभवामः। धन्यवादाः। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै।